परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम्। वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो भगवते रामकृष्णाय। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे भवतां सर्वेषां हार्दं स्वागतं व्याहरामः। परम पूज्यानां श्रीमद् आत्मप्रियानंद स्वामी पादानां प्रणति पुरस्सरं स्वागतं। विदुषः कुप्पा विश्वनाथ शास्त्री महोदयस्य प्रीतिपूर्वकं हार्दं स्वागतं व्याहरामः। विभागीयानां विदुषाम् अध्यापकानाम् अत्र अभ्याससत्रे समुपस्थितानां सर्वेषां भागग्रहीतॄणां च प्रीतिपूर्वकं स्वागतं व्याहरामः। अद्य प्रभृति अस्मिन् संस्कृतदर्शन विभागे अप्पय्य दीक्षित महाभागानां सिद्धान्तलेश संग्रह ग्रन्थे अभ्याससत्रं प्रवर्तते। शास्त्राध्ययन रूपम् इमं ब्रह्मयज्ञं पवित्र वेद मंत्र पाठेन प्रारभामहे। वेद मंत्र पाठार्थम् आहूयन्ते विभागीयाः छात्राः। श्री गुरुभ्यो नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाचिनीवते धीनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। वाग्देव्यै नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ यच्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु
अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्तिः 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 ॐ श्रद्धयाग्निः समिध्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्श्रद्धे ददतः प्रियग्श्रद्धे दिदासतः प्रियं भोजेषु यज्वसो इदम् उदितं कृधे यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वसो अस्माकमुदितं कृधे श्रद्धान् देवा यजमानाः वायुगोपा उपासते श्रद्धागुं हृदयया कूत्या श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परे श्रद्धागुं सूर्यस्य निमृचे श्रद्धे श्रद्धापयेहमा श्रद्धा देवानधिवत्से श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् हविषा वर्धयामसे ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। धन्यवादाः। कृष्णयजुर्वेदीयं श्रद्धासूक्तं पठितवद्भ्यः विभागीयछात्रेभ्यः। भगवतः श्रीरामकृष्णपरमहंसदेवस्य जगन्मातुः श्रीशारदादेव्याः नवयुगाचार्यस्य श्रीमद्विवेकानन्दस्वामिचरणस्य च दिव्यलीलाक्षेत्रम् इदं बेलुडमठपदम्। पश्चिमवङ्गेषु स्थितस्य अस्य बेलुडमठस्य समीपे प्रतिष्ठापितं रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानम् 2500तमे संस्थापिते अस्मिन् शोध संस्थाने 2700तमे आविरासीत् संस्कृत दर्शन विभागः। अयं विभागः अनुदिनं ब्रह्मयज्ञम् आचरति। अध्ययनाध्यापनरूपं ब्रह्मयज्ञम् अनुतिष्ठति। छात्राणां शोधकर्तॄणाम् अध्यापकानां च उत्तरोत्तर कौशलसिद्ध्यर्थम् अभ्याससत्रादिकम् अत्र यथाकालम् आयोज्यते। अस्मिन् पर्याये अप्पय्य दीक्षित महाभागानां सिद्धान्तलेशसंग्रहः अध्ययनस्य विषयत्वेन उपाक्तः।
षोडशशतके बभूव अयं महाभागः अप्पय्य दीक्षितः। तमिळुनाडुराज्ये तिरुवण्णामलै जनपदे अस्य जन्म अभवत्। अल्पे एव वयसि 14 विद्यास्थानानि अधिगतवान् आसीत् अयमाचार्यः। वेदान्तेषु, मीमांसायाम्, अलङ्कारशास्त्रे, व्याकरणे, अन्यत्र च पारदृष्वा आसीद् अयमाचार्यः। अस्य पारदृष्वनः अनेकाः कृतयः। यद्यपि तासु कतिचन एव सम्प्रति उपलभ्यन्ते, तथापि प्रसृतयशाः अयम् अप्पय्यदीक्षितमहाभागः। अस्मिन् ग्रन्थे सिद्धान्तलेशसङ्ग्रह नामके अद्वैतदर्शनस्य विविधाः वादाः समाकलिताः विमृष्टाश्च। एकजीववादः, नानाजीववादः, बिम्बप्रतिबिम्बवादः, साक्षित्ववादः इति एवं बहून् विचारान् सुष्ठु उपस्थापयामास। एवं भूतस्य महत्वपूर्णस्य ग्रन्थस्य तृतीय-चतुर्थ-परिच्छेदयोः अध्ययनरूपम् इदम् अभ्याससत्रम्, वर्कशॉप। अस्मिन् अभ्याससत्रे व्याख्यातृरूपेण मैसूरुराज्यस्य कुवलयदत्तमहोदयः उपस्थितः अस्ति। तस्य हार्दं स्वागतं व्याहरामः। अस्मिन् उद्घाटनसत्रे कुवलयदत्तस्य गुरवः प्रोफेसर कुप्पा विश्वनाथ शास्त्री महोदयाः अत्र उपस्थिताः। विश्वनाथ महोदयः वेदांत न्याय मीमांसादि शास्त्रेषु कृत भूरि परिश्रमः। महोदयस्य प्रीतिपूर्वकं हार्दं स्वागतं व्याहरामः। धन्यवादाः। नमस्कारः। नमस्कारः महोदय। आचार्यस्य विश्वनाथशास्त्रिणः परिचयं कारयतु इति अस्माकं विभागस्य अध्यापकं डॉक्टर शान्तनु अयाचित महोदयम् अनुरुन्धे। श्री गुरुभ्यो नमः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभाग पक्षतः अंतर्जाल माध्यमेन वेदांत ग्रंथ कुसुमस्य सिद्धांत लेश संग्रहस्य इयं कार्यशाला आरभमाना वर्तते, प्रारभ्यते। अस्यां सभायां मुख्यतः ये अस्याः सभायाः कारणभूताः अस्माकं श्रीचरणाः प्रतिकुलाधिपति महाराजपादाः, तेभ्यः प्रणामान् विनिवेदयामि। श्रीमद्भ्यः आत्मप्रियानंद स्वामी महाराजपादेभ्यः प्रणामान् निवेदयामि। ततश्च अन्ये ये स्वामिनः, विभागाध्यक्ष महाराजपादाः, अध्यापकाः, सर्वेभ्यः अपि प्रणामाः। प्रमुखातिथिभ्यः सारस्वतातिथिभ्यश्च यथा योग्यं प्रणामाश्च निवेद्यन्ते।
सर्वेभ्यः छात्रेभ्यः अभिनन्दनानि वितनोमि। अयम् अत्यन्तं प्रमोदविषयः वर्तते यत् अस्माकं विश्वविद्यालयस्य अधिकारिभिः सिद्धान्तलेशसङ्ग्रहस्य श्रवणं विदुषः एन् कुवलयदत्तवर्यस्य मुखारविन्दात् श्रोतव्यं करणीयम् इति अत्यन्तम् आदरः प्रदर्शितः। तस्मादेव सभा इयं प्रारब्धा। तत्रापि कुञ्चिकाभाषणं प्रदातुं समागताः सन्ति केन्द्रीयसंस्कृतविश्वविद्यालयस्य तिरुपतिस्थस्य दर्शनविभागस्थस्य न्यायदर्शनविभागे प्राध्यापकपदवीम् अधिरुह्य संस्कृतशास्त्राणि सेवमानाः पदवाक्यप्रमाणपारावारिणः अनेकसिद्धान्तसेवितस्वान्तः विमलमतयः साक्षात् जगन्मातुः अनुग्रहेण तपस्सामर्थ्ययुक्ताः सञ्जाताः लब्धशब्दविस्तराः अस्माकं प्रियतमाः छात्रवत्सलाः आचार्याः प्रोफेसर के विश्वनाथ शर्मा महाभागाः। तेषां सामर्थ्यं गभीरार्थप्रकाशने अपि अतीव नैपुण्ययुक्तं दृश्यते। अत्र किरातार्जुनीयस्थं पद्यमेकमहं स्मरामि। भवन्ति ते सभ्यतमा विपश्चितां मनोगतं वाचि निवेशयन्ति ये नयन्ति तेष्वप्युपपन्ननैपुणाः गभीरमर्थं कतिचित् प्रकाशताम्। ईदृशं विलक्षणं सामर्थ्यम् आचार्याणाम् अस्ति यत् गम्भीरम् अपि अर्थम् अत्यन्तं निपुणतया सरलतया ते वाचि प्रकाशयन्ति इति। तत्रैव किरातार्जुनीये उक्तं प्रवर्तते नाकृतपुण्यकर्मणां प्रसन्नगम्भीरपदा सरस्वती इति। तादृशं तेजः तादृशं तपः आचार्याणां वाक्यानि श्रुत्वा अस्माभिः पुनः पुनः अनुभूयते एव। इमे आचार्याः प्राध्यापकाः के विश्वनाथ शर्मा महाभागाः प्रथमतः ममैव आचार्याः इत्यतः अहं तान् प्रणतिपुरस्सरं धन्यवादान् ज्ञापयामि। अत्र ते उपस्थिताः सन्ति इति महतः आनन्दस्य विषयम् अहम् अत्यन्तम् आनन्दम् अनुभवामि इति। तत्र विद्वत्प्रवरः इति उपाधिः आचार्यैः लब्धः। तदारभ्य सनातनधर्मसारथिः इत्येतावत् पर्यन्तं 12 पुरस्काराः तैः प्राप्ताः सन्ति। एवम् अनेक पुरस्कारैः सम्मानिताः जगद्गुरुभिः श्रीमद्भिः शृङ्गेरी पीठाधिपतिभिः सम्मानिताः सन्ति। पौनःपुन्येन तत्र येषां सम्माननं विहितं भवति तादृशाः एवम् ईदृशाः अस्माकं गुरवः अत्र उपस्थिताः सन्ति। अस्मासु व्याख्यातृरूपेण यः उपस्थितः एन् कुवलयदत्त महाभागः तस्य आचार्याणां च दर्शनेन वेदान्तपरिभाषास्थं पद्यं स्मर्यते यदन्ते वासि पञ्चास्यैः निरस्ताः भेदिवारणाः इति। तादृशी एव संगतिः अत्र दृश्यते। अतः ईदृशान् विद्यागौरवकारणान् आचार्यान् प्रोफेसर के विश्वनाथवर्यान् सम्प्रार्थये यत् स्वकीयवाक्यपवननोदनेन अस्मान् घर्मकाले अस्मिन् शीतलतां प्रयच्छन्तु इति। एवम् आचार्याः सम्प्रार्थ्यन्ते कृपया स्वविषयम् उपस्थापयन्तु इति। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विमलपटी कमलपुटी पुस्तक रुद्राक्ष शस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलित विपंची विपासि वैरीच। सभायै नमः। सभायाम् उपस्थिताः वेदांत दर्शन विभागाध्यक्षाः श्रीमन्तः स्वामी जपसिद्धानंद महाराजाः एवं तस्मिन्नेव विभागे वर्तमानाः अयाचित शन्तन प्रभृतयः महान्तः विद्वांसः एवं सत्रेऽस्मिन् अध्यापकत्वेन वृताः श्रीमन्तः कुवलयदत्तशर्माणः एवं अन्ये छात्राः उपस्थिताः ज्येष्ठाः सर्वेभ्यः भवद्भ्यः मदीयाः
हार्दाः नमस्काराः। सर्वान् भवतः प्रणम्य अहं यथामति अस्य विषयस्य एकं समग्रं निवेदनं कर्तुम् इच्छामि। महोदयाः, जगतीतले एकः सत्यः सुलभश्च सिद्धान्तः अस्ति। सत्यः सिद्धान्तः अतिसुलभश्च सिद्धान्तः। सः ब्रह्म सत्यं जगन्मिथ्या इति सिद्धान्तः। अत्यन्तं सत्यः, सुलभश्च। अयं सिद्धान्तः बहुधा अस्माभिः परिशीलयितुं शक्यते। ब्रह्मसत्यं जगन्मिथ्या इति चेत् तर्हि अद्वितीयं तद् ब्रह्म, अतः जीवब्रह्मणोरपि ऐक्यम्, अहमपि ब्रह्मैव, अतः सर्वम् एकमेव अस्ति। अहं वा स्याम् अथवा ब्रह्म वा स्यात्। इदम् अद्वितीयत्वं वक्तुम् अत्यन्तं सरलं, वाचा शीघ्रमपि समाप्यते। तथापि अस्य अर्थस्य अवगमने बहवः क्लेशाः समुपतिष्ठन्ते, बहवश्च क्लेशान् अनुभवन्ति। कुतः? प्रत्यक्षसिद्धे अस्मिन् भेदे कथं वा अद्वितीयत्वम् अवगन्तुं शक्यते? प्रत्यक्षसिद्धे मयि अन्यभिन्ने जाग्रति ब्रह्मैव कथम् एकम् अद्वितीयम् इति अवगन्तुं शक्यते? इत्येवं बहुविधाः आशङ्काः अत्र भवन्ति। एवं बहुविधेषु वस्तुषु, जडेषु भासमानेषु ब्रह्म एकमेव अस्ति इति कथं निर्णेतुं शक्यते इत्यपि आशङ्काः भवन्ति। सरलसिद्धान्तः अङ्गीक्रियते चेत्, ओम् इत्यङ्गीक्रियते चेत् अत्यन्तं सुखं भवति, परन्तु नाङ्गीकरोति सर्वेषां मनः। तत्र अस्य सरलस्य सत्यस्य च पारमार्थिकस्य सिद्धान्तस्य समर्थनाय एवं श्रोतॄणां बहुविधानाम् आशङ्कानां निवारणाय च श्रुतिरेव तावत् मातृवत् हितैषिणी बहुधा प्रवर्तते। अत एव छान्दोग्ये 6ष्ठाध्याये एतादृशीं शङ्काम् उपलक्ष्यैव तच्छङ्कानिवारणार्थमेव एकः विस्तृतः उपदेशः प्रारब्धः। तत्र शङ्कायाः मूलं मनसि निहितं, निधाय च ब्रह्म अद्वितीयम् अथवा अद्वितीयम् एकमेव ब्रह्म इति बोधयितुं प्रतिबन्धकं भेदत्रयमस्ति। यतः श्रोता अथवा अहम् एकः अस्मि, अथ च ब्रह्म द्वितीयमस्ति एव, परिदृश्यमानः दृश्यवर्गः अस्ति। एवं भेदेषु त्रिविधेषु सत्सु कथम् अद्वितीयत्वं बोधयितुं शक्यते इत्येव सर्वोऽपि मन्यते, आशङ्काञ्च करोति। अतः एतेषां सर्वेषामपि अद्वितीयत्वं वयं प्रतिपादयामः इति विचिन्त्य, सदैव सौम्येदमग्र आसीदेकमेव अद्वितीयम् इति प्रतिज्ञाय, एकमेव अद्वितीयं सद्वस्तु इति तस्याः प्रतिज्ञायाः दृढीकरणाय यः दृश्यवर्गः अस्ति, सः दृश्यवर्गः कार्यकारण अनन्यत्वन्यायेन ब्रह्मा भिन्नः इति प्रतिपादितम्। कार्यकारणयोश्च भेदो नास्ति। यथा मृदः घटस्य च, ब्रह्म च सर्वकार्यकारणम्, अतः सर्वेषां कार्याणां सर्वेषां जडानां च ब्रह्मणः भेदो नास्ति इति एकं प्रतिपादितम्। एवञ्च दृश्यवर्गः सर्वोऽपि ब्रह्माभिन्नः इत्युपपादितम्। अथ च द्रष्टृवर्गः न ब्रह्मणो भिन्नः, यतः तत्त्वमसि
द्रष्टृवर्गस्य तस्य ब्रह्मणश्च भेदो नास्ति इत्युपपादितम्। उपपादनप्रक्रियाश्च सम्यक् अनुसृताः। तत्र सम्भाव्यमानाः आशङ्काः निरसिताः। यावत्पर्यन्तं श्रोता तद्धास्य विजज्ञौ विजज्ञौ इति न ब्रूयात् तावत्पर्यन्तम् उपपादनम् आवृत्त्या कृतम् इति स्थितिः। परन्तु अत्र बहवः विषयाः बहुषु कोणेषु अस्माभिः पर्यालोचनीयाः सन्ति। यत् इयं छान्दोग्योपनिषत् तत्रापि षष्ठाध्याये एव केवलं अद्वितीयत्वस्य प्रतिपादनं न करोति, अपि तु एतादृश्यः उपनिषदः बह्व्यः सन्ति। ताः अपि उपनिषदः अस्यैव अर्थस्य उपपादनाय आगताः। अस्य उपपादनाय आगताः सर्वाः उपनिषदः एकवाक्यतया ब्रह्म अद्वितीयम् इति आचक्षते। जीवब्रह्मणोर्भेदो नास्ति इति वदन्ति। तस्य अर्थस्य उपपादनार्थं परं भिन्नं भिन्नं पन्थानम् अनुसरन्ति। एकः पथा जीवब्रह्मणोः ऐक्यम् इदम् उपपादितम् इति वक्तुं यथा अस्मिन्नेव छान्दोग्ये एवं रीत्या द्रष्टृवर्गः दृश्यवर्गः इति भेदं कृत्वा द्रष्टृवर्गस्य दृश्यवर्गस्य ब्रह्मणश्च भेदो नास्ति इत्युपपादितम्। तदुपपादनावसरे कार्यकारणानन्यत्वन्यायः आनीतः। तदर्थं ब्रह्मणः दृश्यवर्गस्य च कार्यकारणभावः उपस्थापितः। तस्मिन् कार्यकारणभावे उपस्थापनीये त्रीणि भूतानि उपन्यस्तानि। तेजः आपः अन्नम् इति नाम्ना तेजः जलम् एवं पृथिवी इति भूतानि त्रीणि उपस्थापितानि। तेषां त्रयाणां भूतानां त्रिवृत्करणादिकम् उपस्थापितम्। एतेषां कारणत्वेन ब्रह्मणः एतदभिन्नत्वञ्च उपपादितम्। अद्भिः सौम्यशृङ्गेन तेजो मूलमन्विच्छ तेजसा सौम्यशृङ्गेन सन्मूलमन्विच्छ सन्मूलाः सौम्येमाः सर्वाः प्रजाः सदायतनाः सत्प्रतिष्ठाः इति च सम्यक् उपपादितम्। परन्तु अमुमेव जीवब्रह्मणोरभेदं प्रतिपादयितुं समुपस्थिता तैत्तिरीयोपनिषत् परं पञ्चभूतानि उपपाद्य पञ्चभूतानि ब्रह्मणः कार्याणि इत्युक्त्वा पञ्चानां भूतानां कारणं तत् ब्रह्म, अतः पञ्चभिर्भूतैरभिन्नम् इत्युपपादयन्ती दृश्यते। यथा तस्माद्वा एतस्मादात्मनः आकाशः सम्भूतः, आकाशाद्वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी, पृथिव्याः ओषधयः, ओषधीभ्यः अन्नम्, अन्नात् पुरुषः इति। छान्दोग्योपनिषदि त्रीणि भूतान्युक्तानि, तैत्तिरीयोपनिषदि पञ्चभूतानि उक्तानि। तैत्तिरीयोपनिषदि सिद्धान्तस्य उपपादनप्रकारोऽपि ईषदन्यथा अनुसृतः। अन्नेन पुरुषशरीरं भवति, पृथिव्या पुरुषशरीरं भवति, पाञ्चभौतिकं शरीरं। तस्मिन् पाञ्चभौतिके शरीरे आत्मा प्रविष्टः। प्रविष्टस्यैव तस्य जीवः इति संज्ञा। शरीरे प्रविष्टस्य तस्यैव जीव इति संज्ञा आगता। इदं सर्वमसृजता यदिदं किञ्च तत् सृष्ट्वा तदेव अनुप्राविशत्, तदनुप्रविश्य सच्च यच्च अभवत्, निरुक्तञ्च अनिरुक्तञ्च, निलयनञ्च अनिलयनञ्च, विज्ञानञ्च अविज्ञानञ्च, सत्यञ्च अनृतञ्च सत्यम् अभवत्, यदिदं किञ्च इति सा श्रुतिः उपपाद्यते। यदि जीवब्रह्मणोरेकत्वमेव उपपाद्यं तर्हि छान्दोग्योपनिषदा तैत्तिरीयोपनिषदा इति उपनिषद्द्वयेनापि
समानया रीत्या उपपादनीयमासीत्, परन्तु तथा न उपपादितम्। एवम् ऐतरेयोपनिषदि स इमान् लोकान् असृजत अम्भो मरीचिर्मरमापः इत्यादि उक्त्वा भूतानि अस्पृष्ट्वा एव सृष्टिप्रक्रिया उपन्यस्ता अस्यैव अर्थस्य निर्णयाय। अतः एव तत्र प्रारम्भोऽपि आत्मा वा इदमेक एव अग्र आसीत् इति अस्ति। एवञ्च आत्मनः एकत्वं प्रतिपादयितुम् ऐतरेयोपनिषत् प्रवृत्ता, सा च भूतान्येव न स्पृशति, भूतानि अस्पृष्ट्वा एव साक्षात् लोकसृष्टिं वदति, लोकसृष्ट्यनन्तरं शरीरसृष्टिं वदति, शरीरसृष्टिम् उक्त्वा तस्मिन् शरीरे प्रविष्टः जीवसंज्ञां लभते इति प्रतिपादयति। तस्मिन्नेव शरीरे स्थित्वा स इदं ब्रह्म ततमम् अपश्यत् इति ब्रह्मज्ञानप्रकारम् अथ च अद्वितीयब्रह्मणः ज्ञानं कथं सम्पाद्यम् इति स्पृश्यते। तर्हि इयम् उपनिषद्द्वयात् अत्यन्तं भिन्ना रीतिः जाता। एवं बहुविधाः श्रुतयः सन्ति, बहुविधानि उपनिषद्वाक्यानि सन्ति, यानि भिन्नैर्भिन्नैः प्रकारैः अस्यैव अद्वितीयत्वस्य प्रतिपादनं कुर्वन्ति दृश्यन्ते। मान्याः, यद्यपि अस्माभिः प्रारम्भे सरलसिद्धान्तः, एकसिद्धान्तः, सत्यसिद्धान्तः इति प्रतिज्ञा कृता, सिद्धान्ते सारल्यं तथा वक्तुं न शक्यते, यतः सिद्धान्तः सरलः तदा भवति यदा श्रोतारः सुलभम् अवगच्छेयुः। अयं सिद्धान्तस्तु सृष्ट्यादिकालादारभ्य अद्य यावत् श्रोतारः सुलभं नावगच्छन्ति, महान्तोऽपि नावगच्छन्ति, एवम् अल्पबुद्धयोऽपि नावगच्छन्ति। यदा च महान्तः अल्पबुद्धयः इति बहुविधाः अमुम् अर्थं नावगन्तुं प्रभवन्ति, तर्हि एतेषां सर्वेषाम् अवगमने यः प्रयासः अथवा एतेषां श्रोतॄणां सम्भाव्यमान आशंका निवृत्तौ यः प्रयासः, सः एकरूपः कदाचिदपि भवितुं नार्हति। सः भिन्नरूपः एव भवेत्। एकैकस्य संस्कारः, तत्कृता आशंका च भिन्ने एव भवतः। अतः भिन्नरूपाण्येव उपपादनानि युक्तानि भवन्ति। अतः इमाः सर्वाः श्रुतयः भिन्नैः भिन्नैः प्रकारैः उपपादनानि कुर्वत्यः एकम् अर्थम् उपपादयन्ति। उपपादनप्रकारः भिन्नः भिन्नः भवेत्, परन्तु उपपादनीयं वस्तु तु एकमेव अस्ति। उपपादनीयं वस्तु जीवब्रह्मणोरेकत्वम् अथवा ब्रह्मणः अद्वितीयत्वम् अथवा ब्रह्मणः सत्यत्वम् इति एकमेव अस्ति। उपपादनप्रक्रियाः परं भिद्यन्ते। यदि प्रक्रियाः न भिद्येरन् तर्हि श्रोतॄणाम् आशङ्कानाम् उत्तराणि नैव लभ्येरन्। अतः एवं विधाः भिन्नाः प्रक्रियाः अत्र समुपस्थिताः। एतदर्थमेव ब्रह्मसूत्रेषु एकं सूत्रमस्ति, कारणत्वेन चाकाशादिषु यथा व्यपदिष्टोक्तेः इति सूत्रं तत् प्रथमाध्याये वर्तते। इदं सूत्रम् अमुमेव अर्थम् आदाय यद्यपि वेदान्तेषु भिन्नभिन्नप्रस्थानाः उत्पत्तिश्रुतयः उपलभ्यन्ते, कार्येषु विगानम् इव दृश्यते, तथापि कारणस्वरूपे परं विगानं नास्ति। कुतः? सर्वे इमे वेदान्ताः कारणस्वरूपप्रतिपादनपराः, न तु कार्यस्वरूपप्रतिपादनपराः। कार्यस्वरूपावगमने प्रयोजनाभावात्, कारणस्वरूपावगमने च प्रयोजनसत्त्वात्। अतः कारणस्वरूपं प्रतिपिपादयिषन्तः इमे सर्वे वेदान्ताः
कारणस्वरूपस्य एकत्वं निर्धारयितुं कार्ये विगाने सत्यपि कार्ये भिन्नभिन्नाः प्रकाराः सन्ति चेदपि कार्यस्वरूपं सत्यम् एवं ज्ञानस्वरूपम् आनन्दरूपं च पुनः पुनः आवृत्त्या अभिलपन्ति। तेन च इदं ज्ञायते यादृशं सर्वज्ञं सर्वशक्तिमच्च ब्रह्मकारणत्वेन एकस्याम् उपनिषदि उपन्यस्तं तादृशमेव अन्यस्यामप्युपन्यस्तं कारणत्वेन न तु अन्यादृशम् उपन्यस्तम्। अतः कारणस्वरूपे एव एतेषां सर्वेषां वाक्यानां तात्पर्यमस्ति। कार्यरूपपरिचये च क्षम्यताम्, कार्यस्वरूप निर्धारणे परम् एतेषां तात्पर्यं नास्ति इति सुष्ठु अवगम्यते इति तस्य सूत्रस्य संग्रहतः अर्थः। अनेन इदं ज्ञायते एकः सिद्धान्तः तस्य सिद्धान्तस्य समर्थनाय समुपस्थिताः बहवः प्रकाराः इति उपनिषद्येव उपनिषत्स्वेव वा सम्मतम्। अस्माभिस्तु उपनिषद्भेदेन अयं भेदः दृष्टः, परन्तु एकस्याम् उपनिषदि अपि भिन्नभिन्नप्रस्तावाः सन्ति इति विषयान्तरमप्यस्त्येव। अतः सिद्धान्तसमर्थने एकस्य सिद्धान्तस्य दुरधिगमस्य समर्थने उपपादनप्रक्रियाः भिद्यन्ते इत्यत्र उपनिषदां सम्मतिरस्ति इत्यवगम्यते। एतादृश प्रस्तावे सत्येव ब्रह्मसूत्राणाम् एवं भाष्यग्रन्थस्य च प्रसक्तिर्भवति इत्यपि अत्र अस्माभिः अवश्यं स्मर्तव्यः विषयः। भिन्नभिन्नप्रस्थानाः इमाः श्रुतयः भिन्नैः प्रकारैः उपपादनं कुर्वन्ति चेत् कदाचित् श्रोतारः कदाचित् पाठकाः एतासां श्रुतीनां तात्पर्यं न अवगच्छेयुः अथवा श्रुतीनां तात्पर्ये एतेषां कश्चित् सन्देहः स्यात्। तस्य सन्देहस्य निवृत्तिः कर्तव्या इत्येतदर्थं विचारशास्त्रात्मकं ब्रह्मसूत्रं महर्षिणा भगवता बादरायणेन समारब्धम्। तेषां सूत्राणां व्याख्यानं सरलया भाषया भाष्यरूपेण रचयित्वा जगद्गुरु श्रीमदादिशङ्कराचार्यैः वेदान्तानाम् अद्वितीये ब्रह्मणि तात्पर्यं व्यवस्थाप्य, द्वितीये ब्रह्मणि तु तात्पर्यम् अस्त्येव, अन्यत्र तु तदनुकूलत्वात् तात्पर्यम् आभूत्। भेदे परिदृश्यमाने तत्र तात्पर्यं न स्यात् इति साधु व्यवस्था। प्रसंगे अस्मिन् यदि च सिद्धान्तः संक्लिष्टः अवगमने तदुपपादनाय बहवः प्रकाराः सन्त्येव इत्यङ्गीक्रियते, तर्हि तदनुसारेणैव जगद्गुरु श्रीमदादिशङ्कराचार्यैः स्वभाष्ये एव बहवः भिन्नभिन्नाः प्रस्तावाः कृताः। बहवः प्रस्तावाः सन्ति, बहवः वादाः सन्ति। यथा प्रतिबिम्बवादः, अवच्छेदवादः इति वादद्वयमस्ति। जीवः चैतन्यस्य प्रतिबिम्बः इति वक्तव्यं वा अथवा चैतन्यस्य अवच्छिन्नो भागः इति वक्तव्यं वा इति वादद्वयमस्ति। तत्र वादद्वयं प्रायः भगवत्पादैः स्वस्व सूत्रभाष्यादिषु समर्थितमेव अस्ति। आभास एव च इत्यादौ वा वृद्धिह्रासभाक्त्वम् अन्तर्भावादुभयसामञ्जस्यादेवम् इत्यादि सूत्रव्याख्यानावसरे वा अयं विषयः भगवत्पादैरेव समर्थितः। प्रतिबिम्बवादः, अवच्छेदवादः, एवं जीवः
अविद्यावच्छिन्नो वा अथवा अविद्याप्रतिबिम्बो वा अथवा अन्तःकरणावच्छिन्नो वा अन्तःकरणप्रतिबिम्बो वा जीवस्य उपाधिः अन्तःकरणमात्रं वा अथवा अविद्या एव वा इत्यादयः विषयाः अपि भगवत्पादैः तत्र तत्र भिन्नैरेव प्रकारैः उपपादिताः दृश्यन्ते। ज्ञायते यत् जीवब्रह्मणोरेकत्वं प्रतिपादयितुं कदाचित् युक्तितः अविरुद्धाः भिन्नाः भिन्नाः पन्थानः आदर्तुं शक्यन्ते। श्रुतौ तु प्रतिपादिता युक्तिः अस्माभिः न स्पृष्टा। इदं पौरुषेयं वाक्यम् इति कृत्वा पौरुषेयवाक्येषु युक्तितः उपपन्नानि यानि प्रकारान्तराणि तानि अङ्गीकर्तुं शक्यन्ते इति अनेन साधु सम्मतम्। तदादायैव च जगद्गुरु श्रीमदादिशङ्कराचार्यैः रचितस्य भाष्यग्रन्थस्य व्याख्यातारः बहवः आचार्याणां वाक्यानि भिन्नया भिन्नया रीत्या व्याख्याय प्रकारान्तराणि बहूनि उपस्थापितवन्तः। यथा बहवः आचार्याः, तेषु प्रसिद्धाः आचार्याः पद्मपादाचार्याः, जगद्गुरूणामेव साक्षात् शिष्याः, ते स्वव्याख्याने एकां रीतिम् उपस्थापितवन्तः। तदनुसारिणः विवरणाचार्याश्च स्वव्याख्याने एकां रीतिम् उपस्थापितवन्तः। पदवाक्यप्रमाणपारावारपारिणाः सर्वज्ञकल्पाः श्रीमन्तः वाचस्पतिमिश्रास्तु स्वव्याख्याने भामत्याम् अन्यथा विषयान् उपस्थापितवन्तः। एतयोर्द्वयोः प्रत्यक्षं व्याख्याभेदं वयं द्रष्टुं शक्नुमः। तत्र तत्र द्वयोरपि प्रकारान्तरत्वं सम्यक् वयं द्रष्टुं शक्नुमः। यथा आत्मावारे द्रष्टव्यः इत्यत्र एते विवरणानुयायिनः नियमविधिः इति वदन्ति, भामतीकारास्तु न तत्र विधिः इति वदन्ति। सहकार्यन्तरविधिः इति एकम् अधिकरणं, सहकार्यन्तरविध्यधिकरणम् इति। तस्मिन् अधिकरणे व्याख्याने एव उभयोरपि एवं विप्रतिपत्तिरिव दृश्यते। यतः उपनिषत्स्वेव समारब्धं, यतः भगवत्पादैरपि अयं विषयः अङ्गीकृतः, तस्मात् एते अपि व्याख्याकाराः आचार्याः भिन्नं भिन्नं पन्थानम् अनुसरन्तः मूलस्य अद्वितीयत्वस्य रक्षणार्थं प्रयत्नं कुर्वन्ति। एवं बहुविधाः आचार्याः क्रमशः व्याख्यानव्याख्येयभावः प्रवृद्धः इति यदा आगतं तदा बहवः आचार्याः बहुविधान् नूतनान् कल्पान् उपस्थापयामासुः, येन अस्माकं अद्वितीयत्वस्य अवगमने सौकर्यं भवेत् इति ते मन्यन्ते। अपरोपि विषयः अत्र अस्माभिः अनुसन्धेयः अस्ति। यदा च ब्रह्मसत्यं जगन्मिथ्या इति वा अथवा ब्रह्म एकमेव अद्वितीयम् इति वा श्रुत्या उक्तं, तदा बहवः नासन् इति भाति। परन्तु अनन्तरे काले बहवः समुत्पन्नाः, ये इदं वाक्यम् अमुं सिद्धान्तं च अत्यन्तमेव द्विषन्ति। द्वेषः इत्येव वक्तव्यं, ततः न्यूनम् अस्माभिर्न कर्तव्यम्। ते च इदम् अद्वितीयत्वम् अङ्गीकर्तुमेव नेच्छन्ति। तादृशाः अपि बहवः समुत्पन्नाः। एते न आशङ्किनः, अपि तु विरोधमेव कर्तुम् उपस्थिताः। एतादृशाश्च बहवः उपस्थाय स्वसिद्धान्तं नूतनं विरचय्य, नूतनम् अंडर्लैन् विरचय्य, तस्य नूतनस्य सिद्धान्तस्य समर्थनाय बहुविधाः युक्तिः उपपादितवन्तः। एवञ्च इदानीम् अस्माभिः उपनिषदः आरभ्य व्याख्यानव्याख्येय परम्परा, तत्र
प्रकारवैलक्षण्यम् इति प्रवर्धते इति यावता उक्तम् तावता तत्सिद्धान्तस्य विरुद्धसिद्धान्तः तत्सिद्धान्तविरुद्धसिद्धान्तप्रतिपादकाः केचन ग्रन्थाः तेषां पुनः व्याख्यानव्याख्येयभावः इत्यपि एका परम्परा प्रवृत्ता प्रवृद्धायां सत्यां कश्चित् मध्यस्थम् आत्मानं मन्यमानः इमानपि सिद्धान्तग्रन्थान् पश्येत् तानपि सिद्धान्तग्रन्थान् पश्येत् तर्हि तस्य यावत्यः आशङ्काः सन्ति जीवब्रह्मणोरेकत्वे ताः आशङ्काः द्विगुणिताः त्रिगुणिताश्च भवन्ति आशङ्काः प्रवर्धन्ते एतावत्पर्यन्तं स्वस्यैव आशङ्का आसीत् श्रवणमात्रेण यदा विरुद्धं वाक्यं पश्येत् तदा विरुद्धं वाक्यं सम्यक् वा अथवा इदं सिद्धान्तवाक्यं सम्यक् वा इत्यपि नूतना आशङ्का प्रारभ्येत इमाः आशङ्काः क्रमशः प्रवृद्धिमीयुः तस्याम् अवस्थायां व्याख्यातॄणां भगवत्पाद ग्रन्थव्याख्यानपरम्परायां स्थितानाम् उत्तरदायित्वम् इतोपि प्रवृद्धम् यत् परग्रन्थविमर्शनेन परग्रन्थ अध्ययनेन आशङ्कां प्रवर्धितवान् यः श्रोता पाठकः तस्य ताः आशङ्काः अपि निवर्तनीयाः भवन्ति ताः आशङ्काः अनिवर्त्य वा अयम् अर्थम् अवगन्तुमेव न प्रभवति ब्रह्मणः अद्वितीयत्वम् अवगन्तुमेव न प्रभवति अतः तदपि एकं कार्यं तदपि एकम् उत्तरदायित्वम् एतेषां भुजस्कन्धेषु आपतितम् तदा इमे व्याख्यातारः आचार्याः सप्रयत्नं परग्रन्थेषु कांश्चन विषयानादाय तान् खण्डयित्वा तेषाम् आयुक्तिसहत्वं च उपपाद्य पुनः स्वसिद्धान्तं समर्थयन्तः दृश्यन्ते इदमेकम् अवश्यं स्मर्तव्यम् यत् जगद्गुरु श्रीमदादिशङ्कराचार्य परम्परायां व्याख्यानव्याख्येयभाव ग्रन्थपरम्परायां विद्यमानाः आचार्याः द्वेषेण परं परग्रन्थखण्डनं न कुर्वन्ति द्वेषः पूर्वमेव निषिद्धः अस्ति इति तु अवश्यं स्मर्तव्यम् यथा द्वितीयाध्याय तर्कपादप्रारम्भे भगवत्पादैरेव इदं स्पृष्टम् किं परमतखण्डनेन परद्वेषकरेण इति परमतखण्डनम् अस्माभिः किमर्थं कर्तव्यम् तर्कावष्टम्भः तेषां नास्ति तेषां युक्तिसहत्वं नास्ति इतरेषां मतानाम् इति अस्माभिः किमर्थं खण्डनीयम् तेन परद्वेषः परेषाम् अस्माकं विषये द्वेषः भवति अथवा अस्माकं वा तेषु द्वेषः अस्ति इत्येव खलु सिद्ध्यति इत्याशङ्कितम् आशङ्क्य इदं परद्वेषेण नारभ्यते अपि तु स्वसिद्धान्तसमर्थनायैव आरभ्यते कुतः परतन्त्रमतयः जनाः प्रायेण ते च परतन्त्रप्रज्ञाः जनाः प्रख्यातप्रणयतृकासु स्मृतिषु अवलम्बेरन् तद्बलाच्च श्रुत्यर्थं प्रतिपित्सेरन् अस्मत्कृते च व्याख्याने न विश्वस्युः बहुमानात् स्मृतीनां प्रणेतृषु अतः तेषां प्रज्ञा अस्माभिः सङ्ग्रहणीया तेषां प्रज्ञा सङ्ग्रहणीया चेत् ते यत्र विश्वासं कुर्वन्ति तत्र अस्माभिः युक्तिसहत्वं नास्ति इति प्रतिपादनीयमेव भवति अन्यथा तेषां विश्वासः न्यूनो भवितुं नार्हति इत्येव तत्र उक्तम् संक्षेपतः तर्कपादप्रारम्भे उक्तं स्मृत्यधिकरणे च अयं विषयः स्पृष्टः एवञ्च परमतीय सिद्धान्तानां स्पर्शनमपि अपेक्षितम् इति स्थितम् तेषां खण्डनादिकं च कर्तव्यम् इत्यप्युपस्थितम्
तेषां खण्डनं यावत् न क्रियते तावत् पर्यन्तं सिद्धान्तः श्रोतृभिः अवगन्तुं न शक्यते इत्यपि च स्थितम्। एवञ्च अयम् उपपादनप्रकारः आशङ्कानिवर्तनप्रकारः प्रवर्धमानः जातः, प्रवृद्धिमेव गच्छन् अस्ति। यावद्यावद् आशङ्का भवति तावत् तावत् निवारणप्रयासः कर्तव्यः भवति। अतः तावत् तावत् निवारणप्रयासाः प्रवृद्धाः एव सन्ति। एवञ्च अयं सर्वोऽपि प्रयासः अत्यन्त सरल सुलभ सिद्धान्तस्य ब्रह्मणः अद्वितीयत्वम् इत्येकस्य सिद्धान्तस्य समर्थनाय अयं प्रपञ्चः, विस्तृतः प्रपञ्चः समुपस्थितः। अस्मिन् विस्तृते प्रपञ्चे एतादृश व्याख्याप्रपञ्चे बहुविध प्रकारान्तरस्पर्शप्रपञ्चे बहवः विषयाः सन्ति, बहवः विषयाः स्प्रष्टव्याः सन्ति। ते सर्वे अपि तैस्तैराचार्यैः स्वस्व बुद्ध्यनुसारेण, श्रोत्रनुसारेण, श्रोतॄणाम् आशङ्कानुसारेण, तदाशङ्का मूलभूत अज्ञानानुसारेण, तदाशङ्का मूलभूत परग्रन्थानुसारेण च सम्यक् विहिताः सन्ति। परन्तु एकेनापि आचार्येण स्वयम् उच्यमानः अयं सिद्धान्तः मूलस्य भङ्गकरः भवेत् चेत् सः न आदृतः अस्ति। यदि स्वयं किञ्चित् उच्यते, कश्चित् सिद्धान्तः अथवा कश्चित् प्रकारः उच्यते, सः प्रकारः अद्वितीयत्वस्य भङ्गकरश्चेत् सः प्रकारः केनाप्याचार्येण नादृतः। एवं स्थिते आचार्यैः प्रकारान्तरोपस्थापनम् अवश्यं कर्तव्यम् इत्यापतिते सति बहवः आचार्याः तदनुसारेण प्रकारान्तराणि उपस्थापयामासुः। परन्तु प्रकारान्तराणि तदा तदा स्वस्व मूलग्रन्थव्याख्यानावसरे वा अथवा स्वग्रन्थे तस्य विषयस्य प्रस्तावे वा उपस्थापयामासुः। तेषु प्रकारेषु केचन प्रकाराः सिद्धान्तस्य प्रतिपादने अथवा सिद्धान्तस्य अवगमने अत्यन्तम् उपकारकाः। केचन प्रकाराः सिद्धान्तस्य विरोध्युपम्, केचन प्रकाराः सिद्धान्तने तेषां प्रकाराणां तेषां सिद्धान्तानां सर्वेषामपि एकत्रकरणं प्रायः असर्वज्ञेन न सम्भाव्यते अपि। अतः तेषु सिद्धान्तेषु केचन उपयुक्ताः इति चिन्त्यमानाः केचन सिद्धान्ताः अथवा सिद्धान्तलेशाः श्रीमद्भिः अप्पय्यदीक्षितेन्द्रैः अस्मिन् ग्रन्थे संग्रहतः प्रदर्शिताः। केचन सिद्धान्तलेशाः प्रदर्शिताः, ते अपि च अत्यन्तं सरलया भाषया सरलया रीत्या च संगृह्य विवेचिताः। एते च अप्पय्यदीक्षितेन्द्राः शताधिकग्रन्थकर्तारः इति प्रसिद्धाः। एते च दीक्षितेन्द्राः सर्वज्ञकल्पाः इत्यत्र विवादः एव केनापि न कर्तव्यः। कदाचित् एतेषां कश्चित् विरोधी स्यात् चेदपि सोऽपि विरोधी एते सर्वज्ञाः इति अङ्गीकुर्यादेव। तादृशम् एतेषां सर्वज्ञत्वं सर्वशास्त्रपारङ्गतत्वम् इत्यत्र अविवादं पाण्डित्यम् एतेषाम् आसीत्। सर्वेषु शास्त्रेषु मुकुटायमानाः ग्रन्थाः एभिः आचार्यैः रचिताः। तादृशैः अयं सिद्धान्तलेश संग्रहः इति नाम्ना कश्चित् ग्रन्थः रचितः। तैः प्रारम्भे एव अत्यन्तं सरलाभ्यां द्वाभ्यां श्लोकाभ्याम् अयं सिद्धान्तलेश संग्रहः
कथं प्रामाणिकः इति सम्यक् उपपादितम्। अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रधा सरिदिव महीभेदान् सम्प्राप्य शौरिपदोद्गता जयति भगवत्पाद श्रीमन्मुखाम्बुज निर्गता जननहरणी सूक्तिः ब्रह्माद्वयैकपरायणा इति मंगलश्लोके प्राचीनैर्व्यवहारसिद्धविषयेषु इति द्वितीयश्लोके च। तैः ब्रह्माद्वयैकपरायणा सूक्तिः इत्यारभ्य अस्यैव एतावत्पर्यन्तम् अस्माभिश्चर्चितस्यैव सिद्धान्तस्य समर्थनं सम्यक् तैरपि कृतम्। एते आचार्याः अस्मिन् ग्रन्थे एवं कृतवन्तः यथा ब्रह्मसूत्राणि ब्रह्मसूत्रभाष्यञ्च चतुर्षु अध्यायेषु विभक्तानि विभक्तं वा तद्वदेव अयमपि ग्रन्थः चतुर्षु अध्यायेषु भञ्जनीयः इति प्रथमतः कृतम्। एवञ्च अस्मिन् चत्वारः परिच्छेदाः सन्ति, चत्वारः अध्यायाः वा। तत्र यथा प्रथमतः समन्वयाध्यायः, अनन्तरम् अविरोधाध्यायः, तृतीयः साधनाध्यायः, चतुर्थः फलाध्यायः इति विभागः अस्ति। स्वग्रन्थेऽपि तथैव अध्यायविभागः कृतः। प्रथमं समन्वयविषये ये प्राचीनानां सिद्धान्ताः सिद्धान्तभेदाश्च अपेक्षिताः ते सर्वे अपि सम्यक् उपन्यस्ताः। द्वितीये परिच्छेदे च अविरोधविषये प्राचीनानां ये सिद्धान्तलेशाः ते उपस्थापिताः। तृतीये परिच्छेदे साधनानां विषये ये सिद्धान्तलेशाः ते सर्वे अपि सम्यक् उपन्यस्ताः। चतुर्थे परिच्छेदे च यथा तत्र एवं जीवन्मुक्तिः एवं तत्र मुक्तौ सत्यां कुत्र गमनम् इत्यादि विषयाः लेशतः स्पृष्टाः। चतुर्थः परिच्छेदः अतीव लघीयांश्च वर्तते एतेषां ग्रन्थे। एतैराचार्यैः तृतीयपरिच्छेदे तु अपूर्वाः सिद्धान्तलेशाः बहवः उपन्यस्ताः। तैः वस्तुतः आचार्यैः अयम् उपकारोऽपि कृतः यत् तत्र विकीर्णानां विषयाणाम् एकत्र करणेन अयं सिद्धान्तः इति मनसि यथा गच्छेत्। यथा तृतीयपरिच्छेदे कर्माणि कथम् उपयुज्यन्ते, कर्माणि तत्त्वज्ञाने उपयुज्यन्ते वा न वा इति विचारः प्रारब्धः। क्व कर्मणाम् उपयोगः इति ग्रन्थेन प्रारब्धः। तत्र कर्मणाम् उपयोगविषये साधु निर्णयः यथा अस्माकं भवेत् तथा उपन्यासः कृतः। कर्मणां चित्तशुद्धौ उपयोगः, चित्तशुद्धौ उपयोगे मतद्वयमस्ति। कर्मणां विद्यायाम् उपयोगः विनियोगः, विविदिषायां विनियोगः इति मतद्वयमस्ति। मतद्वये अपि ईषद्भेदेन चित्तशुद्धिद्वारा अथवा विशिष्टगुरुलाभद्वारा विद्यायां साक्षात् परम्परया वा उपयुज्यन्ते इत्ययमर्थः साधु निरूपितः। अथ च कानि कर्माणि उपयुज्यन्ते, नित्यानि वा नैमित्तिकानि वा काम्यानि वा इति विचारः सम्यक् प्रदर्शितः सप्रमाणम्। एवं विधुरादिकृतानि अनधिकारिकृतानि कर्माण्यपि उपयुज्यन्ते वा न वा इत्यत्रापि विचारः साधीयान् प्रतिपादितः। कीदृशमपि वा कर्म भवेत् तत् विहितं वा भवेत्, विहितं तु अवश्यं भवेत्, सगुणं भवेत् निर्गुणं भवेत्, प्रधानं भवेत् गौणं भवेत्, प्रधानाधिकारिकर्तृकं भवेत् गौणाधिकारिकर्तृकं भवेत्, कथञ्चिदपि विद्यायाम् उपयुज्यते एव इत्ययमर्थः दृढीयान् उपपादितः। अत्यन्तं दार्ढ्येन उपपादितः आचार्यैः। तदर्थं सिद्धान्तानां लेशाः बहुविधाः समानीताः। एवं ब्रह्मसाक्षात्कारस्य श्रवणादीनाञ्च कः सम्बन्धः, श्रवणं प्रधानकारणं वा अथवा निदिध्यासनं प्रधानकारणं वा, निदिध्यासनं प्रधानकारणम् इति के वदन्ति, श्रवणं प्रधानकारणम् इति के वदन्ति इत्यपि विचारः साधु उपपादितः अस्ति। एवम् अत्र
अधिकरणे अत्र अध्याये परिच्छेदे वा आचार्यैः एकः अपूर्वः विषयः अपि उपस्थापितः यत् सर्वैरपि ज्ञानमार्गः एव ब्रह्मतत्त्वावगमने प्रधानः प्रतिपाद्यते ज्ञानमार्ग एव अस्ति अन्यः मार्गः नास्ति इति च प्रतिपाद्यते परन्तु निर्गुणं ब्रह्मोपास्ति प्रकारोऽपि एकः अस्ति ब्रह्मणः निर्गुणं ब्रह्मणः उपासना प्रकारोऽपि अस्ति यद्यपि नेदं यदिदम् उपासते इति केनोपनिषद्वाक्यम् अस्ति तथापि तस्य अन्यथा व्याख्यानं कर्तव्यम् अन्यथा व्याख्यानं कृत्वा निर्गुणब्रह्मणः उपासना प्रकारोऽपि अस्ति सः योगवासिष्ठादौ प्रसिद्धः विद्यारण्यस्वामिनाम् अन्येषां वा बहूनां सम्मतः सोऽपि एकः प्रकारः अस्ति परन्तु सः अत्यन्तं विलम्बकरः विलम्बेन फलं प्रददाति तदपेक्षया ज्ञानमार्गः शीघ्रं प्रददाति अतः सः अनुकल्पः इति बहुभिः न स्पृष्टः योगमार्गस्तु अस्त्येव इति एकः नूतनः अंशः प्रतिपादितः सः प्रायः अस्माभिः अन्यत्र उपलब्धुं न शक्यते एवम् आचार्यैः बहुविधाः अत्र प्रसक्तानुप्रसक्ताः अंशाः निरूपिताः मतान्तरीयाणाम् अपि केचन पक्षाः मतान्तरीयाणां पक्षम् अनुसृत्य स्वसिद्धान्तसमर्थनप्रकाराः इत्यादयः बहुविधाः सम्यगेव निरूपिताः एवम् अविद्यायाः तत्त्वज्ञानेन नाशः इत्यस्मिन् प्रस्तावे विशेषः अस्माभिर्धर्तव्यः इत्ययमर्थोऽपि अत्र निरूपितः चतुर्थाध्याये परम् अविद्यालेशानुवृत्तिः कथं भविष्यति अविद्यालेशः नाम कः भवेत् लशुनभाण्डवद् संस्काररूपा वा भवेत् अथवा अन्यादृशा वा भवेत् पञ्चमप्रकार अविद्या निवृत्तिपक्षः कः इत्यादयः विषयाः निरूपिताः मोक्षः पुरुषार्थः कथं भवति इति अतिप्रधान विषयः अत्रैव चतुर्थे अध्याये निरूपितः एवं मोक्षः प्राप्यो वा अप्राप्यो वा इति विचारपुरस्सरं मुक्तस्य स्वरूपं कीदृशं भवति जीवन्मुक्तिरङ्गीक्रियते वा न वा इत्यादयः विषयाः साधु निरूपिताः तत्र तृतीयपरिच्छेदः अत्यन्तम् अपूर्वाणाम् अंशानाम् उपदेशकः अस्ति चतुर्थपरिच्छेदोऽपि बहूनां प्रधानानाम् अंशानां स्पर्शकरः अस्ति अथ च चतुर्षु अपि अध्यायेषु ब्रह्मसूत्रभाष्ये चतुर्षु अपि अध्यायेषु मुक्तस्य स्वरूपं कीदृशं प्रतिपादितम् इत्यत्र तैः एकः अपूर्वः एकः विचारसङ्ग्रहः अपि प्रतिपाद्य प्राचीनैराचार्यैः सर्वैरपि अद्वितीये ब्रह्मणि वेदान्तानां तात्पर्यं प्रदर्शयितुं तदद्वितीयत्वं सुष्ठु मनसि आरोपयितुं च प्रकाराः उपनिषद्वाक्येभ्यः एव बहवः गृहीताः तान् प्रकारान् गृहीत्वा प्रकारेषु भेदः अस्ति चेदपि ते प्रकाराः भिद्यन्ते परस्परं भिद्यन्ते चेदपि अद्वितीयत्वम् एकं परम् अभिद्यमानम् एकमेव मनसि गच्छेत् तद् यथा गच्छेत् तथा अस्माभिः प्रयासः कर्तव्यः इति धिया कृतवन्तः तान् सिद्धान्तलेशान् वयं यदि आद्रियामहे तर्हि अवश्यम् अस्माकं तस्य जीवब्रह्मणोरेकत्वस्य अवगमनं सुलभं भवितुमर्हति इत्ययम् अंशः प्रतिज्ञानुसारं सुष्ठु निरूपितः मान्याः अयम् एकः समुद्रः न सिद्धान्तसमुद्रः अस्ति सिद्धान्तस्तु एकेन वाक्येनैव क्रियमाणः अस्ति सरलसिद्धान्तः अद्वितीयं ब्रह्म अथवा ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति सरलः एव सिद्धान्तः तदुपपादनप्रक्रियाः परं तरङ्गवत् एकानन्तरम् अपरप्रक्रिया इति रीत्या आगच्छन्तः एव सन्ति तदुपपादनप्रक्रिया सर्वाः एकत्र मिलन्ति चेत् समुद्रवत्
अनन्ताः एव सन्ति। तासु प्रक्रियासु अस्माभिः एका काचित् प्रक्रिया गृह्यते चेदपि सम्यक् श्रद्धया सा प्रक्रिया मनसि क्रियते चेदपि सः सरलसिद्धान्तः सत्यसिद्धान्तः सुलभं मनसि आरोहति। एवञ्च अस्माकं पुरतः सिद्धान्तलेशसङ्ग्रहः अस्ति। तस्मिन् ग्रन्थे उपनिबद्धाः आचार्याणां मतविशेषाः सन्ति। तेषु अभिप्रायेषु जगद्गुरूणां श्रीमदादिशङ्कराचार्याणाम् अभिप्रायलेशाः अनुवर्तमानाः सन्ति। तेषु जगद्गुरूणाम् आशयेषु उपनिषद्वाक्यानां तात्पर्य संग्रहाः निबद्धाः सन्ति। उपनिषद्वाक्यानां तात्पर्यं च तत्र अद्वितीये ब्रह्मणि अस्ति। तर्हि एतेषु नाम आचार्यवाक्येषु वा तद्वाक्योपपाद्य पूर्वतनाचार्य वाक्येषु वा अस्माभिः श्रद्धां श्रद्धा निधीयते चेत् अवश्यं जीवब्रह्मणोरेकत्वं वयं सम्यक् साधुवा ज्ञातुं प्रभवामः इति सुष्ठु प्रतिभाति। अतः सः परमात्मा भूतभौतिकसृष्टिकर्ता अस्मान् अनुगृह्णीयात् यत् अयं सिद्धान्तलेशसङ्ग्रहः अस्माकं मनसि गच्छेत्, तेन च आचार्याणां जगद्गुरूणां वाक्यानि मनसि गच्छेयुः, तेन च जीवब्रह्मणोरेकत्वम् उपनिषत् प्रतिपाद्यम् अस्माकं मनोगतं भवेत् इति। तदर्थं वयं तमेव परमात्मानम् अविद्यानिवर्तकं सम्प्रार्थयामहे। सम्प्रार्थ्य एतादृशम् अवकाशं दत्तवद्भ्यः विवेकानंद विश्वविद्यालये अधिकारिभ्यः अन्येभ्यः सर्वेभ्यः जपसिद्धानंद महाराजेभ्यः एवं अन्येभ्यः अधिकारिभ्यश्च धन्यवादान् वितीर्य अहं विरमामि विस्तरात्। एतादृशे कार्यक्रमे सरलवक्ता श्रीमान् कुवलयदत्त शर्मा भवद्भिः अध्यापकत्वेन वृतः इति महान् आनन्दः। एतादृशां विदुषां समवायेन छात्राणामपि ज्ञानाभिवृद्धिः अवश्यं भवेत्। एवं तेषां बहुविधाः आशङ्काः अस्माभिः या स्पृष्टाः ताः निवृत्ताः अपि भवेयुः, तेन सर्वे अपि लाभं प्राप्नुयुः इति अहं दृढं विश्वसिमि। अतः तस्मिन्नपि विषये पुनरेकवारं सर्वेषाम् अभिनन्दनानि वितीर्य अहं विरमामि विस्तरात्। सर्वेभ्यः नमस्कारः। नमस्कारः। आचार्येभ्यः कुञ्चिकाभाषणं प्रदत्तवद्भ्यः प्रोफेसर के विश्वनाथ शर्मा महाभागेभ्यः अस्माकं गुरुवर्येभ्यः प्रणतिपुरस्सरं धन्यवादान् विज्ञापयामि। अधुना अन्तर्जालमाध्यमेन आचार्याः उपस्थाय स्वव्याख्यानेन अस्मान् अनुगृहीतवन्तः। अत्यन्तं कार्यव्यस्ततायां सत्यामपि समागत्य वेदान्तविषयं सरलया शैल्या सरलत्वं गम्भीरत्वं च सिद्धान्तस्य कथं वर्तते इति उभयविधं प्रकाशनं कृतवन्तः। सर्वेषां च आनुकूल्यं कथं स्यात्, कुवलयदत्त महाभागानां स्वगुरुमुखात् स्तुतिश्रवणमपि अत्र जातमस्ति, येन गुरुः यदा शिष्यस्य स्तवनं करोति तदा तत्र काचित् विशेषता किञ्चित् वैलक्षण्यं भवति इति पश्यामः। तस्मात् तादृशाः महन्तः आचार्याः भवन्तः अत्र आगतवन्तः, व्याख्यानं च कृतवन्तः। अतः पुनः पुनः धन्यवादान् वितनोमि। अधुना कालः समागतः अस्ति मुख्यप्रवाचकवर्यस्य वाक्यश्रवणानि कर्तुम्। तेषाम् अपि आपातपरिचयं वच्मि। वेदान्ताध्येतृषु युवविद्वत्सु अत्यन्तं प्रसिद्धाः एन् कुवलयदत्त महाभागाः।
एतेषां सामवेदरहस्यान्तम् इति अध्ययनं वेदान्तशास्त्राध्ययनं च सञ्जातमस्ति। तत्र अनेकानि शास्त्राणि विशेषतः अधीत्य स्थिताः इमे अनेकान् पुरस्कारान् अपि प्राप्तवन्तः वर्तन्ते। अद्वैतरत्नम्, अद्वैतवेदान्तशिरोमणिः, विद्वन्मणिः, वेदान्तशास्त्रविद्वान्, अद्वैतवेदान्तविशारदः इत्यादिभिः अनेकैः पुरस्कारैः पुरस्कृताः, पठनपाठनादिकार्येषु अतीव दक्षाः, सरलहृदयाः, पितृसेवादिकार्ये दक्षाः, गुरुवाक्यपरिपालकाः। तेषामपि वस्तुतः समयः तथा न वर्तते, अथापि अस्मासु दयया समयं कथञ्चित् सम्पाद्य उपस्थिताः ते एन् कुवलयदत्तवर्याः सन्ति। ते महान्तः विद्वांसः सिद्धान्तलेशसङ्ग्रहादिकं दुरवगाह्यं ग्रन्थजातं लीलया सरलशैल्या व्याख्यान्ति इति तेषां विशेषः। अहमपि तेषां मुखात् वेदान्तपरिभाषा ग्रन्थम् अधीतवान् अस्मि। अतः ते गुरवः एव मम अपि भवन्ति। तेभ्यः नमस्कारः। तानहं सम्प्रार्थये यत् सभायामस्यां स्वकीयं प्रारम्भिकं किञ्चिद् वस्तु उपपाद्य अल्पारम्भः क्षेमकरः इति न्यायेन किञ्चिदेव व्याख्यानं विधाय अस्मान् अनुगृह्णन्तु इति। श्री गुरुभ्यो नमः। साध्यक्षायै सभायै नमः। अत्र उपस्थितान् अन्तर्जालमाध्यमेन उपस्थितान् गुरून् सम्प्रणम्य सर्वान् विद्वत्तलजान् च प्रणम्य यथामति किञ्चित् निरूप्यते सिद्धान्तलेशसङ्ग्रहम् अधिकृत्य। तत्र अस्माभिः गुरुचरणैः सुस्पष्टं सिद्धान्तलेशसङ्ग्रहस्य विषयः प्रतिपादितः अत्र। अतः मया किञ्चिदिव स्वानुभवम् इदानीं प्रकट्यते मया। मम सिद्धान्तलेशसङ्ग्रहेण अस्माभिः किं ज्ञातुं शक्यते, कः तादृशः उपयोगः अस्माकं वर्तते इति। मम इदानीं ब्रह्मसत्यं जगन्मिथ्या इत्येव वेदान्तानां सिद्धान्तः, परमः सिद्धान्तः वर्तते। वक्तुम् अतीव सुलभमस्ति, किन्तु ज्ञातुं च अतीव क्लिष्टं। गुरुचरणैः तत् प्रतिपादितं। कुतः इत्युक्तौ तत्र मिथ्यात्वविषये, द्वैतमिथ्यात्वविषये बहवः सन्देहाः भवन्ति। सर्वं सदिति उपलभ्यते खलु, तर्हि कथं द्वितीयस्य मिथ्यात्वं स्यात् इति अवश्यं सन्देहः अस्माकं भवत्येव। तर्हि तत्र द्वैतमिथ्यात्वविषये एकैकरीत्या समाधानम् अपेक्षितं भवति। नाम एकमेव समाधानं सर्वेषां संशयनिवारकं भवति इति वक्तुं न शक्यते। प्रकारान्तरेण एकैकविधस्य सन्देहस्य निवृत्तिर्भवति। तत्र किञ्चित् उदाहरणं स्वीकुर्मः। अत्रैव सिद्धान्तलेशसङ्ग्रहे एकः विषयः आगतः। ब्रह्मज्ञानेन अविद्यानिवृत्तिर्भवति इति वदन्ति। इदानीम् एकस्य ब्रह्मज्ञानेन अविद्यायाः निवृत्तौ सर्वस्यापि मुक्तिः स्यात्। यतः एकैव अविद्या, तस्याः निवृत्तौ सर्वस्यापि मुक्तिर्भवत्येव। यदि एकस्य यद् ब्रह्मज्ञानं जातं तेन अविद्यायाः निवृत्तिर्नास्ति चेत् ज्ञानिनोपि मुक्तिर्न स्यात् इति शङ्का तु आगच्छत्येव। एवञ्च ज्ञानेन अज्ञाननिवृत्तौ सर्वमुक्तिः, ज्ञानेन अज्ञान अनिवृत्तौ ज्ञानिनोपि मोक्षः न स्यात् इति शङ्कायां
तत्र एकं समाधानम् उक्तं, सर्वसर्वगता जातिः इति मते गोत्वं यथा सर्वासु गोव्यक्तिषु संसृज्यमानमपि एकस्याः व्यक्तेः नाशे सति तां व्यक्तिं विहाय व्यक्त्यन्तरे तत् तथैव तिष्ठति, यथा पूर्वं तिष्ठति। तद्वत् मूलाविद्या सर्वैः सह संसृज्यते, किन्तु यस्मिन् ब्रह्मज्ञानं इति ब्रह्मज्ञानरूपा अखण्डाकारवृत्तिः यस्मिन् पुरुषे उदेति तं पुरुषं विहाय पुरुषान्तरे यथा पूर्वं तिष्ठति अविद्या इति तत्र एकं समाधानम् उक्तम्। अनेन समाधानेन केषाञ्चित् संशयनिवृत्तिर्भवति। तत्र बहूनि समाधानानि उक्तानि। तत्र अन्यदपि समाधानं वर्तते, अविद्या नानात्वम् अङ्गीकृत्य। तत्र मूलाविद्या इति एका वर्तते, तद्वैलक्षण्येन अविद्यारूपाणि अज्ञानानि बहूनि सन्ति, एवञ्च यस्य ज्ञानम् उत्पद्यते तस्य अविद्या निवृत्तिः इति अपरं समाधानम्। अथवा मूलाविद्यायाः एव शक्तयः सर्वेषु पुरुषेषु वर्तन्ते शक्तयः, तेषां शक्तिविशेषाणां ज्ञानेन निवृत्तिर्भवति इति रीत्या तत्र बहूनि समाधानानि उक्तानि। एकैकं समाधानम् एकैकस्य स्वसंशयनिवृत्तिद्वारा द्वैतमिथ्यात्वनिश्चये आनुकूल्यं सम्पादयिष्यति। इत्येवं रीत्या सर्वत्रापि यत्र यत्र सिद्धान्तविषये सन्देहः आगच्छति तत्र सर्वत्रापि बहुभिः समाधानैः सर्वेषां संशयनिवृत्तिः अत्र जायते। एतादृश सिद्धान्तलेशसङ्ग्रहस्य अत्र कार्यक्रमः अत्र आयोजितः वर्तते विवेकानन्द विश्वविद्यालयेन। अयं महान् सन्तोषदायकः विषयः। तत्रापि माम् अध्यापकत्वेन अत्र आहूतवन्तः, सोऽपि महान् आनन्ददायकः विषयः। किन्तु कथञ्चित् अत्र क्लेशात् अहं साक्षात् आगन्तुम् इदानीं न प्रभवामि, अन्तर्जालमाध्यमेनैव पाठयामि इति कश्चन क्लेशदायकः विषयः। तथापि माम् आहूतवन्तः इति अहं धन्यवादान् वदामि। एवञ्च सर्वेभ्यः नमस्कारान् उक्त्वा अत्र विरमामि। श्रीमद्भ्यः एन् कुवलयदत्त महाभागेभ्यः सादरं धन्यवादाः, नमस्काराश्च। ते अत्यन्तं व्यस्ताः सन्ति, अथापि अत्र उपस्थाय अस्मान् अनुगृहीतवन्तः। इतः परञ्च मासं यावत् पुनः प्रतिदिनं पाठं पाठयिष्यन्ति। अन्तर्जालमाध्यमेनैव पुनः अस्मान् समग्रं तृतीयं चतुर्थं च परिच्छेदं सिद्धान्तलेशसङ्ग्रहस्य बोधयिष्यन्ति। अतस्तेभ्यः स्वागतं, धन्यवादाश्च उभयं वितनोमि। अन्यच्च इदानीं कालः अस्ति, अस्याः सभायाः समाप्तिकालः सन्निकटम् आगतः वर्तते। ततः पूर्वमहं अस्माकं विभागपक्षतः धन्यवादार्पणं विधास्यामि। तत्रादौ अस्माकं विश्वविद्यालयस्य प्रतिकुलाधिपतिभ्यः आत्मप्रियानन्दस्वामी महाराजपादेभ्यः नमस्कारपूर्वकं धन्यवादान् वितनोमि। ततश्च ये विभागाध्यक्ष महाराजपादाः सन्ति तेभ्योऽपि विद्वद्भ्यः गौरवं प्रदातुम् इच्छुकेभ्यः धन्यवादान् प्रयच्छामि। पुनः अन्येभ्यः सर्वेभ्योऽपि अध्यापकवर्येभ्यः छात्रेभ्यश्च धन्यवादाः। मुख्यतया
अयं यः कार्यक्रमः अद्य प्रारभ्यते तस्य मुख्यातिथ्यं स्वीकृत्य अत्र उपस्थितेभ्यः अस्माकं प्रियेभ्यः आचार्येभ्यः प्रोफेसर् के विश्वनाथ वर्येभ्यः अस्मद्गुरुभ्यः विशेषतया धन्यवादान् समर्पयामि। अन्ये च महाभागाः एन् कुवलयदत्तवर्याः अत्र समागताः सन्ति। तेभ्यः अपि सादरं सश्रद्धं प्रणामपूर्वकं धन्यवादान् वितनोमि। अन्येभ्यः कर्मकरेभ्यः सर्वेभ्यः तान्त्रिकनियामकेभ्यः मिलन् मलिक् इत्यादिभ्यः धन्यवादान् वितनोमि। अन्ये च विश्वविद्यालयस्य ये कर्मकराः सन्ति, कर्मचराः सन्ति, बाह्याः द्रष्टारः श्रोतारः च ये सन्ति, पठितारश्च ये छात्राः सन्ति, सर्वेभ्यः उपस्थितेभ्यः ज्ञातेभ्यः अज्ञातेभ्यः अत्र उच्चरितेभ्यः अनुच्चरितेभ्यश्च सर्वेभ्यः धन्यवादाः। अन्यच्च धन्यवादसमर्पणोत्तरं नियमजातं किञ्चित् कथयामि। अस्यां कार्यशालायां भागग्रहीतृभ्यः केचन नियमाः उच्यन्ते। ये तावत् भागं गृह्णन्ति तेभ्यः प्रथमः नियमः उच्यते यत् प्रतिदिनं यथासमयं ये उपतिष्ठन्ति तेभ्यः एव प्रमाणपत्रं प्रदास्यते। अन्ये ये नियमाः आनुषङ्गिकतया प्राप्यन्ते, यानि च परिवर्तनानि भविष्यन्ति तानि तदा तदा महाराजपादाः स्वयमेव मेल् माध्यमेन सूचयिष्यन्ति इति उक्त्वा इदानीं शान्तिपाठेन वयमस्य कार्यक्रमस्य समापनं करिष्यामः इति च निवेदयामि। हरिः ओम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। हरिः ओम्। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्ता शारदां प्रणमाम्यहम्। शारदा